वाग्यज्ञेन कल्पताम्। ओम अनुभव पंचविंशतिः। अहो निरंजनः शान्तः बोधोऽहं प्रकृतेः परः एतावन्तमहं कालम् अहं मोहविडम्बितः यथा प्रकाशयत्येकः देही देहं जगत्तथा अतो मम जगत्सर्वम् अभवन्न च किञ्चन सशरीरमहो विश्वं परित्यज्य मयाधुना कुतश्चित् कौशलादेव परमात्मावलोक्यते यथा नतो यतो भिन्नाः तरङ्गाः फेन बुद्बुदाः आत्मनो न तथा भिन्नम् विश्वात्मनि विनिर्गतम् तन्तुमात्रो भवेदेव पटो यद्वद्विचारितः आत्मतन्मात्रमेवेदम् तद्वद्विश्वं विचारितम् यथैवेक्षुरसोत्क्षिप्ताः तेन व्याप्ता न शर्करा तथा विश्वं मयि क्षिप्तं मया व्याप्तं निरन्तरम् आत्मा ज्ञानाज्जगद्भ्रान्तिः आत्मज्ञानान्न भासते रज्ज्वज्ञानादहिर्भ्रान्तिः तज्ज्ञानाद्भासते नहि प्रकाशो मे निजं रूपं नातिरिक्तोऽस्म्यहं ततः यदा प्रकाशते विश्वं तदाहं भास एव हि अहो विकल्पितं विश्वम् अज्ञानान्मयि भासते रूप्यं शुक्तौ फणीहारे वारिसूर्यकरे तथा मत्तो विनिर्गतं विश्वं मय्येव लयमेतिः मृदि कुम्भो जले वीचिः कनके कटको यथा अहो अहं नमो मह्यं विनाशो यस्य नास्ति मे ब्रह्मादिस्तम्भपर्यन्त जगन्नाशेऽपि तिष्ठतः अहो अहं नमो मह्यं एकोऽहं देहवानपि क्वचिन्न गन्ता नागन्ता व्याप्य विश्वमवस्थितः अहो अहं नमो मह्यं दक्षोऽहं नास्ति मत्समः असंस्पृष्टशरीरेण येन विश्वं चिरं धृतम् अहो अहं नमो मह्यं यस्य मे नास्ति किञ्चन अथवा यस्य मे सर्वं यद्वा ज्ञानस्य गोचरः हानं हेयं तथा हाता तृतयं नास्ति वास्तवम् अज्ञानाद्भाति यत्रेदं सोऽहमस्मि निरञ्जनः द्वैतमूलमहो दुःखं नान्यत्तस्यास्ति भेषजम् दृश्यमे तन्मृषा सर्वम् एकोऽहं छिद्रसोमलः बोधमात्रोऽहमज्ञानात् उपाधिः कल्पितो मयि एवं विमृशतो नित्यं निर्विकल्पस्थितं मम सशरीरमहो विश्वं न किञ्चिदिति निश्चितम् शुद्धचिन्मात्रमात्माहं तत्का स्यात् कल्पनाधुना
शरीरं स्वर्गनरकौ बन्धमोक्षौ सुखं तथा कल्पनामात्रमेवैतत् किं कार्यं मे चिदात्मनः अहो जनसमूहेऽपि न द्वयं पश्यतो मम अरण्यमिव संवृत्तं क्वरतिं करवाण्यहम् नाहं देहो न मे देहः जीवो नाहमहं हि चित् कल्पनामात्रमेवैतत् किं कार्यं मे चिदात्मनः मय्यानन्दाम्बुधौ चित्त वातस्तस्मात् समुत्थितैः अहो भुवनकल्लोलैः विचित्रैर्भानमुत्थितम् मय्यानन्दमहाम्भोधौ चित्तवाते प्रशाम्यति अभाग्यजीववणिजः जगत्स्रोतोऽपि नश्वरम् मय्यानन्दमहाम्बोधौ आश्चर्यं जीववीचयः उद्यन्ति घ्नन्ति खेलन्ति प्रविशन्ति स्वभावतः अहो मयि स्थितं विश्वं वस्तुतो न मयि स्थितम् न मे बन्धोऽस्ति मोक्षो वा भ्रान्तिः शान्ता निराश्रया ॐ